नारायणीयं दशकं 3 श्लोकं 3 कृपा ते कृपा ते कृपा ते जाता चेत् कृपा ते जाता चेत् कृपा ते जाता चेत् किम् इव किमिव न हि लभ्यं किमिव न हि लभ्यं तनुभृतां कृपा ते जाता चेत् कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां किमिव न हि लभ्यं तनुभृतां कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीय क्लेश औघ प्रशमन दशा मदीय क्लेशौघ प्रशमन दशा नाम कियति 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 कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीय क्लेशौघ प्रशमन दशा नाम कियति मदीय क्लेशौघ प्रशमन दशा नाम कियति मदीय क्लेशौघ प्रशमन दशा नाम कियति कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीय क्लेशौघ प्रशमन दशा नाम कियति कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीय क्लेशौघ प्रशमन दशा नाम कियति कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीय क्लेशौघ प्रशमन दशा नाम कियति कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीय क्लेशौघ प्रशमन दशा नाम कियति न के लोके अस्मिन् न के लोके अस्मिन् न के लोके अस्मिन् न के लोके अस्मिन् अनिशम् अयि अनिशम् अनिशमयि शोक अभिरहिताः
शोक अभिरहिताः शोकाभिरहिता शोकाभिरहिताः शोकाभिरहिताः न के लोके अस्मिन् न के लोके अस्मिन् न के लोके अस्मिन् अनिशमयि शोकाभिरहिताः अनिशमयि शोकाभिरहिताः अनिशमयि शोकाभिरहिताः न के लोके अस्मिन् अनिशमयि शोकाभिरहिताः न के लोके अस्मिन् अनिशमयि शोकाभिरहिताः न के लोके अस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ताः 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 मुक्ताः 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 भवद्भक्ता मुक्ताः भवद्भक्ता मुक्ताः भवद्भक्ता मुक्ताः सुखगतिम् असक्ता सुखगतिम् असक्ता सुखगतिम् असक्ता सुखगतिमसक्ता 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 विदधते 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 सुखगतिमसक्ता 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 विदधते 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 भवद्भक्ता मुक्ताः भवद्भक्ता मुक्ताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते सुखगतिमसक्ता विदधते सुखगतिमसक्ता विदधते भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते न के लोके अस्मिन् अनिशमयि शोकाभिरहिताः न के लोके अस्मिन् अनिशमयि शोकाभिरहिताः न के लोके अस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते न के लोके अस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते न के लोके अस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते न के लोके अस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते कृपाते जाता चेत् किमिव न हि लभ्यं तनुभृतां कृपाते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियती मदीयक्लेशौघप्रशमनदशा नाम कियती मदीयक्लेशौघप्रशमनदशा नाम कियती कृपाते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियती कृपाते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियती कृपाते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोके अस्मिन् अनिशमयि शोकाभिरहिताः न के लोकेऽस्मिन् अनिशमयि शोकाभिरहिताः न के लोकेऽस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते
भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते न के लोके अस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते न के लोके अस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते न के लोके अस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोके अस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोकेऽस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोके अस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोकेऽस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोकेऽस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोकेऽस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते।